ॐ श्री गुरुभ्यो नमः। हरिः ॐ। ब्रह्मजिज्ञानं प्रथमं पुरस्तात् विचेमतः सुरुचो वेणावः स बुद्धिया उपमा अस्य विष्ठाः शतश्च योनिमसतश्च विवः पिता विराजामृषभो रयीणाम् अन्तरिक्षं विश्वरूप आविवेश तमर्कैरभ्यर्चन्ति वत्सं ब्रह्मसन्तं ब्रह्मणा वर्धयन्तः ब्रह्मदेवान जनयत् ब्रह्मविश्वमिदं जगत् ब्रह्मणः क्षत्रन्निर्मितं ब्रह्मब्राह्मण आत्मना अन्तरस्मिन्निमे लोकाः अन्तर्विश्वमिदं जगत् ब्रह्मैव भूतानां ज्येष्ठं तेन कोऽर्हति स्पर्धितुं ब्रह्मन् देवास्त्रयस्त्रिगुंशत् ब्रह्मन्निन्द्रप्रजापतिः ब्रह्मन् हविश्वाभूतानि नावीवान्तः समाहिता चतस्र आशा प्रचरन्त्वग्नयः इमन्नो यज्ञन्नयतु प्रजानन् घृतं पिन्वन्नजरगुं सुवीरं ब्रह्मसमिद्भवत्याहुतीनां वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात्। ॐ Thank you.
ॐ विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममे रजागुंसि यो अस्कभायदुत्तरगुं सधस्तं विचक्रमानस्त्रे धूरुगायः तदस्य प्रियमभिपातो अस्यां नरो यत्र देवयवो मदन्ति उरुक्रमस्य स हि बन्धुरित्था विष्णोः पदे परमे मध्व उत्सह प्रतद्विष्णुस्तव ते वीर्याय मृगो न भीमः कुचरो गिरिष्ठाः यस्योरिषु त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वा परो मात्रया तनुवावृधान न ते महित्वमन्वश्नुवन्ति उभे ते विद्मरजसे पृथिव्या विष्णो देवत्वं परमस्य वित्से विचक्रमे पृथिवी मेषयेतां क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो अस्य कीरयो जनासः उरुक्षितिगुं सुजनिमाचकार त्रिर्देवः पृथिवी मेषयेतां विचक्रमे सतर्च सम्महित्वा प्रविष्णुरस्तु तव सस्तवीयान् त्वेष गृह्यस्य स्थविरस्य नाम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ Thank you.
Oh.
परिणो रुद्रस्य हेतर्वृणक्तु परित्वेषश्च दुर्मदिरघायोः अवस्तिरा मगवद्भ्यस्तनुष्वमीढ्वस्तोकाय तनयाय मृडया स्तुहि श्रुतं कर्त स नैयुवानं मृगन्न भीममुपहत्नुमुग्रम् मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसा न आचर विनाकं बिभ्रता गहि अर्हन् बिबर्षिसायका निधन्व अर्हन्निष्कय्य जतं विश्वरूपम् अर्हन्निदन्दयसे विश्वमद्भुवम् न वावोजीयो रुद्रत्वदस्ति त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुंसर्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयस्त्वं पूषा विधतः पासि नुत्मना आवो राजानमध्वरस्य रुद्रगुंहोतारगुं सत्ययजुगुं रोदस्योः अग्निं पुरातन यत्नो रचिद्धाद्धिरण्यरूपमवसे कृणुध्वं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। Mm-hmm.
Thank you.
Thank you.
ॐ भूमिर्भूम्ना द्यौर्वरिणान्तरिक्षं महित्वा उपस्थे दे देव्यथितेऽग्निमन्नादमन्नाद्यायादधे आयङ्गौ पृष्णिरक्रमीदसनन्मातरं पुनः पितरञ्च प्रयन्त्सुवः त्रिगुंशद्धाम विराजति वाक्पतङ्गाय सिश्रिये प्रत्यस्य वहत्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्यख्यन्महिषस्सुवः यत्त्वा क्रुद्धः परोपपमन्युनायदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवावसवश्च समाभरन् मनोज्योतिर्जुषतामाज्यं विच्छिन्नै यज्ञगुंसमिमं दधातु बृहस्पतिस्तनुतामिमन्नो विश्वे देवा इहमादयन्ताम् सप्तते अग्ने समिधः सप्त जिह्वाः सप्त ऋषयः सप्त धाम प्रियाणि सप्त होत्राः सप्त धात्वा यजन्ति सप्त योनिरापृणस्वा घृतेन पुनरूर्जा निवर्तस्व पुनरग्न इषायुषा पुनर्नः पाहि विश्वतः सह रय्या निवर्तस्वाग्ने पिन्वस्वधारय विश्वप्स्नुया विश्वतस्परि लेकः सलेकः सुलेकस्तेन आदित्या आज्यञ्जुषाणा वियन्तु केतस्स केतस्सुकेतस्तेन आदित्या आज्यञ्जुषाणा वियन्तु विवस्वागुम् अदितिर्देवज्योतिस्तेन आदित्या आज्यञ्जुषाणा वियन्तु ॐ Yeah.
ब्रह्मण उज्जहार प्राणेशिरकृत्तिवासाः पिनाकी ईशानो देवः सन आयुर्दधातु तस्मै जुहोमि हविषाघृतेन विभ्राजमानः शरीरस्य मध्याद्रोचमानो घर्मरुचिर्य आगात् समृत्युपाशानपनुद्य घोरा निहायुषेणो घृतमत्तु देवः ब्रह्मज्योतिर्ब्रह्मपत्नीषु गर्भं यमादधात्पुरुरूपं जयन्तं सुवर्णरम्भगृहमर्कमर्च्यं तमायुषे वर्धयामो घृतेन श्रियं लक्ष्मीमौपलामम्बिकां कां षष्ठीं च यामिन्द्रसेनेत्युदाहुः तां विद्यां ब्रह्मयोनिगं स्वरूपामिहायुषे तर्पयामो घृतेन दाक्षायण्यः सर्वयोन्यः सुयोन्यः सहस्रसो विश्वरूपा विरूपाः ससूनवः सपतयः सयूथ्या आयुषेणो घृतमिदं जुषन्तां दिव्यागणा बहुरूपाः पुराणा आयुश्चिदो न प्रमथ्नन्तु वीरान् तेभ्यो जुहोमि बहुधा घृतेन मानः प्रजागुम्रीर्षो मूत वीरान् एकः पुरस्ताद्य इदं बभूव यतो बभूव भुवनस्य गोपाः यमप्येति भुवनगुंसाहं पराये स नो हविर्घृतमिहायुषेत्तु देवः वसून् रुद्राणादित्यान् मरुतोऽथ साद्यान् निर्भून्यक्षान् गन्धर्वागश्च पितृगश्च विश्वान् भृगून् सत्पागश्चाङ्गिरसोऽथ सर्वान् घृतगुं हुत्वा स्वायुष्यामः यामशश्वत् विष्णो त्वन्नो अन्तमः शर्म यच्छ सहन्त्या प्रतेधारा मधुस्तुत उत्सन्दुह्रते अक्षितम् आभिर्गीर्भिर्यदतो न ऊनमाप्यायज हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रा रुजासि भूयिष्ठभाजो अध ते स्याम ब्रह्म प्रावातिष्मतन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ Thank you.
अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजावतीः पुरुरूपा इह स्युः
इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने प्रणते च शिक्षति उपेद्ददाति न स्वं मुषायति भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्लेणि दधाति देवयुं न तानशन्ति न दभाति तस्करः नैना अमित्रो व्यथिरादधर्षति देवागश्चयाभिर्यजते ददाति च ज्योगित्ताभिः सचते गोपतिः सह नता अर्वा रेणुककाटो अश्नुते न सद्गस्कृतन्त्रमुपयन्ति ता अभी उरुगायमभयन्तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः इमाया गावः स जना स इन्द्रः इच्छा मे धृता मनसा चिदिन्द्रम् यूयं गावो मेद यथा कृशञ्चित् अश्लीलं च कृणुता सुप्रतीकं भद्रं गृहं कृणुथ भद्रवाचः बृहद्वो वय उच्यते सभासु प्रजावते सूयवसगुं मृषन्तीः शुद्धा अपस्सुप्रपाणे पिबन्तीः मा वस्तेन ईशतमाघसगुंसः परिवोहेति रुद्रस्य वृञ्ज्यात् उपेदमुपपर्चनम् आसुगोषूपपृच्छ्यताम् उपर्षभस्य रेतसे उपेहेन्द्र तव वीर्ये ॐ